अथर्ववेदोक्तं देवी सूक्तम् ॐ अहमित्यष्टरजस्य सूक्तस्य भागं वृणी ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुप्छन्दः देवी माहात्म्यपाठे विनियोगः अथ ध्यानम् ॐ सिंहस्थाशशिशेखरामरकता प्रकश्चतुर्विर्भुजै शंखं चक्रधनुस्सराश्च ददती नेत्रस्तिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीरणन्नो पुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। ॐ अहं रुद्रैर्वसुभिश्चराम्यहमादित्यैरुतभिस्वदेवैः अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमस्मि नोभा अहं सोममाहनसं बिभर्म्यहं द्वष्टारमुदभूषणं भगम् अहं दधामि द्रविणम् अविस्मते सुप्राव्ये हे यजमानाय सुन्मते अहं राष्ट्रे संगमनी वसूनां त्रिकुदशे प्रथमा यज्ञानां तामा देवा विदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति मया सोवन्नमत्ययो विपश्यति यः प्राणिति ययीं शृणोत्युक्तम् अमन्तभूमान्त उपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्तुमानुषेभिः यं कामयेतन्तमुग्रं कृणोमि तं ब्रह्माण्डं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तबाहु अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सुवे पितरमस्य मूर्धन् मम योनिरस्वन्दः समुद्रे ततो वितिष्ठे भुवनानि विस्फोतामोन्द्यां वर्ष्मणोपस्पृशामि अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परयिना पृथिव्यै तावती महिना सम्बभूव। हरिः ओम्। अथ तन्त्रोक्तं देवी सूक्तम् ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदास्मदां रौद्रायै नमो नित्यायै गौर्यै दात्रै नमो नमः ज्योत्स्यानै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रियदां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिणै ख्यातै तदेव कृष्णायै धूम्रायै सततं नमः अधिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छान्दिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं दस्यै व्याधिदेव्यै नमो नमः। चितिरूपेण या कृष्णन्मेतद् व्यापस्थिता जगा नमस्तस्यै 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 नमो नमः। सुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु साना शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा या साम्प्रतं चोद्धतदैत्यदापितै रश्माभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ अहमित्यष्टरजस्य सूक्तस्य भागं वृणीऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीया ऋचो जगति शिष्टानां त्रिष्टुप्छन्दः देवी माहात्म्यपाठे विनियोगः अथ ध्यानम्। ॐ सिंहस्थास्शशिशेखरा मरकता प्रकश्चतुर्विर्भुजै शङ्खं चक्रधनुस्सराश्च ददती नेत्रस्तिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीरणन्नो पुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। ॐ अहं रुद्रैर्विरिव सुभिश्चराम्यहमादित्यैरुतभिस्वदेवैः अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमस्मि नोभा अहं सोममाहनसं बिभर्म्यहं द्वष्टारमुदभूषणं भगम् अहं दधामि द्रविणम् अविस्मदे सुप्राव्ये हे यजमानाय सुन्मते अहं राष्ट्रे संगमनी वसूनां त्रिकुदशे प्रथमा यज्ञानां तामा देवा विदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति मया सोवन्नमत्ययो विपश्यति यः प्राणिति ययीं शृणोत्युक्तम् अमन्तभूमान्त उपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्तुमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माण्डं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तबाहु अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सुवे पितरमस्य मूर्धन् मम योनिरस्वन्दः समुद्रे ततो वितिष्ठे भुवनानि विस्फोतामोन्द्यां वर्ष्मणोपस्पृशामि अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परयिना पृथिव्यै तावती महिना सम्बभूव। हरिः ओम्। अथ तन्त्रोक्तं देवी सूक्तम्। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणदास्मदां रौद्रायै नमो नित्यायै गौर्यै दात्रै नमो नमः। ज्योत्स्यानै चेन्द्ररूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रियर्दां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिणै ख्यातै तदेव कृष्णायै धूम्रायै सततं नमः। अधिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः।
नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति संविदा। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्येत्यभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छान्दिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं तस्यै व्यापिदेव्यै नमो नमः। चितिरूपेण या कृष्णन्मेतद् व्याप्यस्थिता जगा। नमस्तस्यै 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 नमो नमः। सुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता। करोतु साना शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा। यासाम्प्रतं चोद्धतदैत्यदापितै रश्माभिरीसा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ अहमित्यष्टरजस्य सूक्तस्य भागं वृणीऋषिः। सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता। द्वितीया ऋचो जगति शिष्टानां त्रिष्टुप्छन्दः। देवी माहात्म्यपाठे विनियोगः अथ ध्यानम्। ॐ सिंहस्थास्शिशेखरामरकताप्रकश्चतुर्विर्भुजै शङ्खं चक्रधनुस्सराश्च ददती नेत्रस्तिभिः शोभिता। आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीरणन्नो पुरा। दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला। ॐ अहं रुद्रैर्वसुभिश्चराम्यहमादित्यैरुतभिस्वदेवैः। अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमस्मि नोभा। अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुदभूषणं भगम्। अहं दधामि द्रविणम् अविस्मते सुप्राव्ये हे यजमानाय सुन्मते। अहं राष्ट्रे संगमनी वसूनां त्रिकुदशे प्रथमा यज्ञानां। तामा देवा विदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति। मया सोवन्नमत्ययो विपश्यति यः प्राणिति य ईं शृणोत्युक्तम्।
अमन्तभूमान्त उपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्तुमानुषेभिः यं कामयेतन्तमुग्रं कृणोमि तं ब्रह्माण्डं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तबाबु अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सुवे पितरमस्य मूर्धन् मम योनिरस्वन्दः समुद्रे ततो वितिष्ठे भुवनानि विस्फोतामोन्द्यां वर्ष्मणोपस्पृशामि अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परयिना पृथिव्यै तावती महिना सम्बभूव हरिः ओम् अथ तन्त्रोक्तं देवी सूक्तम् ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदास्मदां रौद्रायै नमो नित्यायै गौर्यै दात्रै नमो नमः ज्योत्स्यानै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रियदामृद्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिणै ख्यातै तदेव कृष्णायै धूम्रायै सततं नमः अधिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छान्दिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं दस्यै व्याधिदेव्यै नमो नमः चितिरूपेण या कृष्णन्मेतद् व्याप्यस्थिता जगा नमस्तस्यै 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 नमो नमः सुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु साना शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा यासाम्रतं चोद्धतदैत्यदापितै रश्माभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिना सर्वापदो भक्तिविनम्रमूर्तिभिः ॐ अहमित्यष्टरजस्य सूक्तस्य भागं वृणीरिषिः
सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया ऋचो जगति शिष्टानां त्रिष्टुप्छन्दः देवी माहात्म्यपाठे विनियोगः अथ ध्यानम् ॐ सिंहस्थास्शशिशेखरामरकताप्रकश्चतुर्विर्भुजै शङ्खं चक्रधनुस्सराश्च ददती नेत्रस्तिभिः शोभिता आमुक्ताङ्गदहारकङ्कणरणत्काञ्चीरणन्नो पुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोलसत्कुण्डला ॐ अहं रुद्रैर्वसुभिश्चराम्यहमादित्यैरुतभिस्वदेवैः अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमस्मि नोभा अहं सोममाहनसं बिभर्म्यहं द्वष्टारमुदभूषणं भगम् अहं दधामि द्रविणम् अविस्मदे सुप्राव्ये हे यजमानाय सुन्मते अहं राष्ट्रे संगमनी वसूनां त्रिकुदशे प्रथमा यज्ञानां तामा देवा विदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति मया सोवन्नमत्ययो विपश्यति यः प्राणिति ययीं शृणोत्युक्तम् अमन्तभूमान्तौ पक्ष्यन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्तुमानुषेभिः यं कामयेतन्तमुग्रं कृणोमि तं ब्रह्माण्डं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सर्वे हन्तबाबु अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेशा अहं सुवे पितरमस्य मूर्धन मम योनिरस्वन्दः समुद्रे ततो वितिष्ठे भुवनानि विस्फोतामोन्द्यां वर्ष्मणोपस्पृशामि अहमेव वातैव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परयिना पृथिव्यै तावती महिना सम्बभूव हरिः ओम् अथ तन्त्रोक्तं देवी सूक्तम् ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदास्मदां रौद्रायै नमो नित्यायै गौर्यै दात्रै नमो नमः ज्योत्स्यानै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रियदां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिणै ख्यातै तदेव कृष्णायै धूम्रायै सततं नमः अधिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छान्दिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाकुलेषु या भूतेषु सततं दस्यै व्याधिदेव्यै नमो नमः। चितिरूपेण या कृष्णन्मेतद् व्यापस्थिता जगा नमस्तस्यै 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 नमो नमः। सुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु साना शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा यासाम्रतं चोद्धतदैत्यदापितै रश्माभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः।